श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं पंचषष्टितमः सर्गः अंगद पृष्ठा गजादयः कपियूतपा एकैकेनोत्तरोत्तरं दशयोजन वृद्धिक्रमेण दशयोजन दशयोजनतोन नवतियोजन पर्यन्तं प्लवने स्वस्व शक्तिं न्यवेदयन् तेनैव पृष्टो जाम्बवान् स्वीयां शतयोजनोल्लङ्घन शक्तिं निवेद्य प्रतिनिवर्तने संशयम् अदर्शयन् स्वीय लंघन निवर्तन शक्तिं वर्णयन्तं तं भृत्योचिते अस्मिन् कार्ये न स्वामिना प्रयतितव्यम् इति जाम्बवान् निषेधति गत्यंतरा भावात् पुनः प्रायोपवेशनमेव वरमिति निर्णीय प्रकृत कार्य साधने अंगदेन पृष्टो जाम्बवान् तदंगीकृत्य हनुमन्तं प्रवर्तयति अतांगदवच श्रुत्वा ते सर्वे वानरर्षभाः स्वं स्वं गतौ समुत्साहं ऊचुस्तत्र यथाक्रमं राजो गवाक्षो गवयः शरभो गन्धमादनः मैन्दश्च द्विविदश्चैव अंगदो जाम्बवांस्तथा आबभाषे राजस्तत्र प्लवेयं दशयोजनं गवाक्षो योजनान्याः गमिष्यामीति विंशतिं शरभो वानरस्तत्र वानरांस्तानुवाचतः त्रिंशतं तु गमिष्यामि योजना नाम प्लवंगमाः वृषभो वानरस्तत्र वानरांस्तानुवाचः चत्वारिंशत् गमिष्यामि योजनानां न संशयः वानरास्तु महातेज अब्रवीत् गन्धमादनः योजनानां गमिष्यामि पञ्चाशत् तु न संशयः मैन्दस्तु वानरस्तत्र वानरांस्तानुवाचः योजनानां परं षष्टिमहं प्लवितुमुत्सहे ततस्तत्र महातेज द्विविधः प्रत्यभाषत गमिष्यामि न सन्देहः सप्ततिं योजनान्यहम् सुषेणस्तु महातेजः सत्त्ववान् कपि सत्तमः अशीतिं प्रति जानेऽहं योजनानां पराक्रमे तेषां कथयतां तत्र सर्वांस्तानु तानुमान्य च ततो वृद्धमस्तेषां जाम्बवान् प्रत्यभाषत पूर्वस्माम् आक्रमत्मासीत् कश्चिद् गतिपराक्रमः ते वयं वयसः अपारम् अनुप्राप्ताः स्म साम्प्रतम् किं तु नैवं गते शक्यम् इदं कार्यमुपेक्षितुं यदर्थं कपिराजश्च रामश्च कृतनिश्चयौ साम्प्रतं कालमस्माकं यागतिस्तां निबोधत नवतिं योजनानां तु गमिष्यामि न संशयः तांश सर्वान् हरिश्रेष्ठान् जाम्बवान् इदमब्रवीत् वेतावदेवासीत् गमने मे पराक्रमः स्वल्वेतावदेवासीत् गमने मे पराक्रमः मया वैरोचने यज्ञे प्रभविष्णुः सनातनः प्रदक्षिणीकृतः पूर्वं क्रममाणिस्त्रिविक्रमः स इदानीमहं वृद्धः प्लवने मन्दविक्रमः यौवने च तदासीन्मे अप्रमतिमं परं बलमप्रतिमं प्रमं परम् यौवने च तदासीने बलमप्रतिमं परं सम्प्रत्येतावदेवाद्य शक्यं मे गमने स्वतः
नैतावताच्च संसिद्धिः कार्यस्यास्य भविष्यति। अतोतर मुदारार्थमब्रवीत् अङ्गदस्तदा तदा अनुमान्य तदा प्राज्ञो जाम्बवन्तं महाकपिम्। अहमेतद् गमिष्यामि योजनानां शतं महत्। निवर्तने तु मे शक्तिः स्यान्न वेति न निश्चितम्। तमुवाच हरिश्रेष्ठं जाम्बवान् वाक्यकोविदः। ज्ञायते गमने शक्तिस्तव हरिरुक्ष सत्तमम्। कामं शतसहस्रं वा न ह्येष विधिरुच्यते। योजनानां भवान् शक्तो गन्तुं प्रतिनिवर्तितुम्। नहि प्रेषयिता तात स्वामी प्रेष्य कतञ्चन। भवतायं जन सर्व प्रेष्य प्लवग सत्तम। भवान् कलत्र समस्माकं स्वामी भावे व्यवस्थितः। स्वामी कलत्रं सैन्यस्य गतिरेषा परन्तप। अपि वै तस्य कार्यस्य भवान् मूलमरिन्दम। तस्मात् कलत्रवत्तात प्रतिपाल्यः सदा भवान्। मूलमर्थस्य संरक्षम् एष कार्यविदां नयः। मूले हि सति सिध्यन्ति गुणाः सर्वे फलोदयाः। तद्भवानस्य कार्यस्य साधनं सत्यविक्रम। बुद्धिविक्रम सम्पन्नो हेतुरत्र परन्तप। गुरुश्च गुरुपुत्रश्च त्वं हि नः कपि सत्तम। भवन्तमाश्रित्य वयं समर्थ ह्यर्थसाधने। उक्तवाक्यं महाप्राज्ञं जाम्बवन्तं महाकपिः। प्रत्युवाचोत्तरं वाक्यं वालीसूनुर ताङ्गदः वालीसूनुरताङ्गदः। यदि नाहं गमिष्यामि नान्यो वानरपुङ्गवः। पुनः पुनस्वल्विदमस्माभिः कार्यं प्रायोपवेशनम्। न ह्य कृत्वा हरिपते सन्देशं तस्य धीमतः। तत्रापि गत्वा प्राणानां न पश्ये परिरक्षणं। स हि प्रसादे चात्यर्थ कोपे च हरीश्वरः। अतीत्य तस्य सन्देशं विनाशो गमने भवेत्। तत्तथा ह्यस्य कार्यस्य न भवत्यन्यथा गतिः। तद्भवानेव दृष्टार्थः सञ्चिन्तयितुमर्हसि। सोऽङ्गदेन तदा वीरः प्रत्युक्तः प्लवगर्षभः। जाम्बवानुत्तमं वाक्यं प्रोवाचेदं ततोऽङ्गदम्। तस्य ते वीरकार्यस्य न किञ्चित् परिहास्यते। एष सञ्चोदयाम्येनं न यः कार्यं साधयिष्यति। ततः प्रतीतं प्लवतां वरिष्ठम् एकान्तमाश्रित्य सुखोपविष्टम्। सञ्चोदयामास हरिप्रवीरो हरिप्रवीरं हनुमन्तमेव। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे पञ्चषष्टितमः सर्गः।